यो लोकरक्षार्थमिहावतीर्य वैकुण्ठलोकात् सुरवर्यवर्यः शेषाचले तिष्ठति यो न वद्ये तं वेङ्कटेशं शरणं प्रपद्ये। पद्मावती मानसराजहंसः कृपाकटाक्षानुगृहीतहंसः हंसात्मनादिष्टनिजस्वभावस्तं वेङ्कटेशं शरणं प्रपद्ये। महाविभूतिः स्वयमेव यस्य पदारविन्दं भजते चिरस्य तथापि योऽर्थं भुवि सञ्चिनोति तं वेङ्कटेशं शरणं प्रपद्ये। य आश्विने मासि महोत्सवार्थं शेषाद्रिमारुह्य मुदाति तुङ्गं यत्पादमीक्षन्ति तरन्ति ते वै तं वेङ्कटेशं शरणं प्रपद्ये। प्रसीद लक्ष्मीरमण प्रसीद प्रसीद शेषाद्रिशय प्रसीद दारिद्र्य दुःखादिभयं हरस्व तं वेङ्कटेशं शरणं प्रपद्ये। यदि प्रमादेन कृतोपराधः श्रीवेङ्कटेशाच्युतलोकबाधः समामवत्वं प्रणमामि भूयस्तं वेङ्कटेशं शरणं प्रपद्ये। न मत्समो यद्यपि पातकीः न तत्स्वमहकारुणिकोऽपि चेह विज्ञापितं मे शृणु शेषशायिन् तं वेङ्कटेशं शरणं प्रपद्ये। वेङ्कटेशाष्टकमिदं त्रिकालं यः पठे नरः स सर्वपापनिर्मुक्तो वेङ्कटेशप्रियो भवेत्। यो लोकरक्षार्थमिहावतीर्य वैकुण्ठलोकात् सुरवर्यवर्यः शेषाचले तिष्ठति यो न वद्ये तं वेङ्कटेशं शरणं प्रपद्ये। पद्मावती मानसराजहंसः कृपाकटाक्षानुगृहीतहंसः हंसात्मनादिष्टनिजस्वभावस्तं वेङ्कटेशं शरणं प्रपद्ये। महाविभूतिः स्वयमेव यस्य पदारविन्दं भजते चिरस्य तथापि योऽर्थं भुवि सञ्चिनोति तं वेङ्कटेशं शरणं प्रपद्ये। य आश्विने मासि महोत्सवार्थं शेषाद्रिमारुह्य मुदाति तुङ्गं यत्पादमीक्षन्ति तरन्ति ते वै तं वेङ्कटेशं शरणं प्रपद्ये। प्रसीद लक्ष्मीरमण प्रसीद प्रसीद शेषाद्रिशय प्रसीद दारिद्र्य दुःखादिभयं हरस्व तं वेङ्कटेशं शरणं प्रपद्ये। यदि प्रमादेन कृतोपराधः श्रीवेङ्कटेशाच्युतलोकबाधः स मामवत्वं प्रणमामि भूयस्तं वेङ्कटेशं शरणं प्रपद्ये। न मत्समो यद्यपि पातकीः न त्वत्समः कारुणिकोऽपि चेह विज्ञापितं मे शृणु शेषशायिन् तं वेङ्कटेशं शरणं प्रपद्ये। न मत्समो यद्यपि पातकीः न त्वत्समः कारुणिकोऽपि चेह विज्ञापितं मे शृणु शेषशायिन् तं वेङ्कटेशं शरणं प्रपद्ये। वेङ्कटेशाष्टकमिदं त्रिकालं यः पठे नरः स सर्वपापनिर्मुक्तो वेङ्कटेशप्रियो भवेत्। इति श्रीवासुदेवानन्द सरस्वती विरचितं श्री वेङ्कटेश स्तोत्रं सम्पूर्णम्।